तर्कप्रवेश आंशिकपरीक्षार्थं प्रश्नोत्तराभ्यासः अनुवर्तते। सुखस्य कारणं धर्मः इति प्रतीतो निरूप्यनिरूपकभावसम्बन्धस्य भानं दर्शयत। सुखस्य कारणं धर्मः इति प्रतीतो धर्मः विशेष्यः, तत्र कारणत्वं विशेषणं, कारणत्वे सुखं विशेषणं, कारणत्वे सुखस्य निरूपितत्वसम्बन्धः भासते। सुखे कारणत्वस्य निरूपकत्वसम्बन्धः लभ्यते। येन निरूप्यते स निरूपकः इति नियमः। धर्मस्य कारणत्वं सुखेन निरूप्यते, अतः सुखं धर्मगतकारणत्वस्य निरूपकं भवति। कार्यनिरूपितं कारणत्वं, कारणतानिरूपकं कार्यम् इति यावत्। धर्मः कारणं, सुखं कार्यं, सुखनिष्ठं कार्यत्वं, धर्मनिष्ठं कारणत्वम्। इत्थञ्च धर्मनिष्ठकारणतानिरूपितं सुखनिष्ठकार्यत्वं, सुखनिष्ठकार्यतानिरूपितं धर्मनिष्ठकारणत्वम् इति निष्कर्षः। अग्रे प्रश्नः। अज्ञानस्य कार्यं बन्धः इति प्रतीतो निरूप्यनिरूपकभावसम्बन्धस्य भानं दर्शयत। उत्तरम्। अज्ञानस्य कार्यं बन्धः इति प्रतीतो बन्धः विशेष्यः, तत्र कार्यत्वं विशेषणं, कार्यत्वे अज्ञानं विशेषणं, कार्यत्वे अज्ञानस्य निरूपितत्वसम्बन्धः भासते। अज्ञाने कार्यत्वस्य निरूपकत्वसम्बन्धः लभ्यते। येन निरूप्यते स निरूपकः इति नियमः। बन्धस्य कार्यत्वम् अज्ञानेन निरूप्यते, अतः अज्ञानं बन्धनिष्ठकार्यत्वस्य निरूपकं भवति। कारणनिरूपितं कार्यत्वं, कार्यतानिरूपकं कारणम् इति यावत्। अग्रे प्रश्नः। ब्रह्मणः वाचकः प्रणवः इति प्रतीतो निरूप्यनिरूपकभावसम्बन्धस्य भानं दर्शयत। ब्रह्मणः वाचकः प्रणवः इति प्रतीतो प्रणवः ओङ्कारः विशेष्यः, तत्र वाचकत्वं विशेषणं, वाचकत्वे ब्रह्म विशेषणं, वाचकत्वे ब्रह्मणः निरूपितत्वसम्बन्धः भासते। ब्रह्मणि वाचकत्वस्य निरूपकत्वसम्बन्धः लभ्यते। येन निरूप्यते स निरूपकः इति नियमः। प्रणवस्य वाचकत्वं ब्रह्मणा निरूप्यते, अतः ब्रह्म प्रणवगतवाचकत्वस्य निरूपकं भवति। वाच्यनिरूपितं वाचकत्वं, वाचकतानिरूपकं वाच्यम् इति यावत्। प्रणवः वाचकः, ब्रह्म वाच्यं, प्रणवनिष्ठं वाचकत्वं, ब्रह्मनिष्ठं वाच्यत्वं, ब्रह्मनिष्ठवाच्यत्वनिरूपितं प्रणवनिष्ठवाचकत्वं, प्रणवनिष्ठवाचकत्वनिरूपितं ब्रह्मनिष्ठवाच्यत्वम् इति निष्कर्षः। पादपशब्दस्य वाच्यो वृक्षः इति प्रतीतो निरूप्यनिरूपकभावसम्बन्धस्य भानं दर्शयत। पादपशब्दस्य वाच्यो वृक्षः इति प्रतीतो वृक्षः विशेष्यः, तत्र वाच्यत्वं विशेषणं, वाच्यत्वे पादपशब्दः विशेषणं, वाच्यत्वे पादपशब्दस्य निरूपितत्वसम्बन्धः भासते। पादपशब्दे वाच्यत्वस्य निरूपकत्वसम्बन्धः लभ्यते। येन निरूप्यते स निरूपकः इति नियमः। वृक्षस्य वाच्यत्वं पादपशब्देन निरूप्यते, अतः पादपशब्दः वृक्षगतवाच्यत्वस्य निरूपकः भवति। वाचकनिरूपितं वाच्यत्वं, वाच्यत्वनिरूपकं वाचकम् इति यावत्। औष्ण्यस्य आश्रयः तेजः इति प्रतीतो निरूप्यनिरूपकभावसम्बन्धस्य भानं दर्शयत। औष्ण्यस्य आश्रयः तेजः इति प्रतीतो तेजः विशेष्यं, तत्र आश्रयत्वं विशेषणम्, आश्रयत्वे औष्ण्यं विशेषणम्, आश्रयत्वे औष्ण्यस्य निरूपितत्वसम्बन्धः भासते। आश्रयत्वस्य औष्ण्ये निरूपकत्वसम्बन्धः लभ्यते। येन निरूप्यते स निरूपकः इति नियमः। तेजसः आश्रयत्वम् औष्ण्येन निरूप्यते, अतः औष्ण्यं तेजोनिष्ठ आश्रयत्वस्य निरूपकं भवति। आधेयनिरूपिता आधारता आश्रयता, आधारतानिरूपकः आधेयः इति यावत्। तेजः आश्रयः, औष्ण्यम् आधेयम्। तेजोनिष्ठम् आधारत्वम्, औष्ण्यनिष्ठम् आधेयत्वम्। तेजोनिष्ठ आधारत्वनिरूपितम् औष्ण्यनिष्ठ आधेयत्वम्, औष्ण्यनिष्ठ आधेयत्वनिरूपितं तेजोनिष्ठ आधारत्वम् इति निष्कर्षः। वह्नेः व्याप्यो धूमः इति प्रतीतो निरूप्यनिरूपकभावसम्बन्धस्य भानं दर्शयत। वह्नेः व्याप्यो धूमः इति प्रतीतो धूमः विशेष्यः, तत्र विशेषणं व्याप्यत्वं, व्याप्यत्वे विशेषणं वह्निः।
व्याप्यत्वे वह्नेः निरूपितत्वसम्बन्धः भासते, वह्नौ व्याप्यत्वस्य निरूपकत्वसम्बन्धः लभ्यते। येन निरूप्यते स निरूपकः इति नियमः। धूमस्य व्याप्यत्वं वह्निना निरूप्यते, अतः वह्निः धूमगतव्याप्यत्वस्य निरूपको भवति। व्यापकनिरूपिता व्याप्यता, व्याप्यतानिरूपको व्यापकः इति यावत्। वह्निः व्यापकः, धूमः व्याप्यः। वह्निनिष्ठं व्यापकत्वं, धूमनिष्ठं व्याप्यत्वं। वह्निनिष्ठव्यापकत्वनिरूपितं धूमनिष्ठव्याप्यत्वं, धूमनिष्ठव्याप्यत्वनिरूपितं वह्निनिष्ठव्यापकत्वम् इति निष्कर्षः। वृष्टिपातस्य व्यापको मेघसञ्चारः इति प्रतीतौ निरूप्यनिरूपकभावसम्बन्धस्य भानं दर्शयत। वृष्टिपातस्य व्यापकः मेघसञ्चारः इति प्रतीतौ मेघसञ्चारः विशेष्यः, तत्र व्यापकत्वं विशेषणं। व्यापकत्वे वृष्टिपातः विशेषणं। व्यापकत्वे वृष्टिपातस्य निरूपितत्वसम्बन्धः भासते। वृष्टिपाते व्यापकत्वस्य निरूपकत्वसम्बन्धः लभ्यते। येन निरूप्यते स निरूपकः इति नियमः। मेघसञ्चारस्य व्यापकत्वं वृष्टिपातेन निरूप्यते, अतः वृष्टिपातः मेघसञ्चारगतव्यापकत्वस्य निरूपकः भवति। व्याप्यनिरूपिता व्यापकता, व्यापकतानिरूपकः व्याप्यः। सुपां प्रकृतिः प्रातिपदिकम् इति प्रतीतौ निरूप्यनिरूपकभावसम्बन्धस्य भानं दर्शयत। सुपां प्रकृतिः प्रातिपदिकम् इति प्रतीतौ प्रातिपदिकं विशेष्यं, तत्र प्रकृतित्वं विशेषणं। प्रकृतित्वे सुप् विशेषणं। प्रकृतित्वे सुपः निरूपितत्वसम्बन्धः भासते। सुपि प्रकृतित्वस्य निरूपकत्वसम्बन्धः लभ्यते। येन निरूप्यते स निरूपकः इति नियमः। प्रातिपदिकस्य प्रकृतित्वं सुपा निरूप्यते, अतः सुप् प्रातिपदिकगतप्रकृतित्वस्य निरूपको भवति। प्रत्ययनिरूपितं प्रकृतित्वं प्रकृतित्वनिरूपकः प्रत्ययः इति यावत्। सुप् प्रत्ययः प्रातिपदिकं प्रकृतिः। सुप्निष्ठं प्रत्ययत्वं प्रातिपदिकनिष्ठप्रकृतित्वं। सुप्निष्ठप्रत्ययत्वनिरूपितं प्रातिपदिकनिष्ठप्रकृतित्वं, प्रातिपदिकनिष्ठप्रकृतित्वनिरूपितं सुप्निष्ठप्रत्ययत्वम् इति निष्कर्षः। धातूनां प्रत्ययः तिङ् इति प्रतीतौ निरूप्यनिरूपकभावसम्बन्धभानं दर्शयत। धातूनां प्रत्ययः तिङ् इति प्रतीतौ तिङ् विशेष्यः, तत्र प्रत्ययत्वं विशेषणं। प्रत्ययत्वे धातुः विशेषणं। प्रत्ययत्वे धातूनां निरूपितत्वसम्बन्धः भासते। धातुषु प्रत्ययत्वस्य निरूपकत्वसम्बन्धः लभ्यते। येन निरूप्यते स निरूपकः इति नियमः। तिङः प्रत्ययत्वं धातुभिः निरूप्यते, अतः तिङगतप्रत्ययत्वस्य निरूपकाः धातवः भवन्ति। प्रकृतिनिरूपितं प्रत्ययत्वं प्रत्ययत्वनिरूपिका प्रकृतिः इति यावत्। अतिवृष्टिप्रयोज्यं दुर्भिक्षम् इति प्रतीतौ निरूप्यनिरूपकभावसम्बन्धभानं प्रदर्शयत। अतिवृष्टिप्रयोज्यं दुर्भिक्षम् इति प्रतीतौ दुर्भिक्षं विशेष्यं, तत्र प्रयोज्यत्वं विशेषणं। प्रयोज्यत्वे अतिवृष्टिः विशेषणं। प्रयोज्यत्वे अतिवृष्टेः निरूपितत्वसम्बन्धः भासते। अतिवृष्टौ प्रयोज्यत्वस्य निरूपकत्वसम्बन्धः लभ्यते। येन निरूप्यते स निरूपकः इति नियमः। दुर्भिक्षस्य प्रयोज्यत्वम् अतिवृष्ट्या निरूप्यते, अतः अतिवृष्टिः दुर्भिक्षगतप्रयोज्यत्वस्य निरूपिका भवति। प्रयोजकनिरूपिता प्रयोज्यता, प्रयोज्यतानिरूपकः प्रयोजकः इति यावत्। अतिवृष्टिः प्रयोजिका, दुर्भिक्षं प्रयोज्यम्। अतिवृष्टिनिष्ठप्रयोजकता, दुर्भिक्षनिष्ठप्रयोज्यता। अतिवृष्टिनिष्ठप्रयोजकता निरूपित दुर्भिक्षनिष्ठप्रयोज्यता, दुर्भिक्षनिष्ठप्रयोज्यता निरूपिता अतिवृष्टिनिष्ठप्रयोजकता इति निष्कर्षः। अग्नौ दाहाभावस्य प्रयोजको मणिः इति प्रतीतौ निरूप्यनिरूपकभावसम्बन्धस्य भानं दर्शयत। अग्नौ दाहाभावस्य प्रयोजको मणिः इति प्रतीतौ मणिः विशेष्यः, प्रयोजकत्वं तत्र विशेषणं। प्रयोजकत्वे दाहाभावः विशेषणं। प्रयोजकत्वे दाहाभावस्य निरूपितत्वसम्बन्धः भासते। दाहाभावे प्रयोजकत्वस्य निरूपकत्वसम्बन्धः लभ्यते। येन निरूप्यते स निरूपकः इति नियमः। मणेः प्रयोजकत्वं दाहाभावेन निरूप्यते, अतः मणिगतप्रयोजकत्वस्य निरूपकः दाहाभावः भवति। प्रयोज्यनिरूपिता प्रयोजकता, प्रयोजकतानिरूपकः प्रयोज्यः इति यावत्। नभोवृत्तिशब्दः
इति प्रतीतौ निरूप्यनिरूपकभावसम्बन्धस्य भानं दर्शयत। नभो वृत्तिः शब्दः इति प्रतीतौ शब्दः विशेष्यः, तत्र वृत्तित्वं विशेषणं। वृत्तितायां नभः विशेषणं। वृत्तितायां नभसः निरूपितत्वसम्बन्धः भासते। नभसि वृत्तितायाः निरूपकत्वसम्बन्धः लभ्यते। येन निरूप्यते स निरूपकः इति नियमः। शब्दस्य वृत्तित्वं नभसा निरूप्यते, अतः नभः शब्दनिष्ठवृत्तित्वस्य निरूपकं भवति। आधारनिरूपिता आधेयता, आधेयता निरूपकः आधारः इति यावत्। वृत्तिता नाम आधेयता, नभः नाम आकाशम्। सरसि प्रकारः शैवालम् इति प्रतीतो निरूप्यनिरूपकभावसम्बन्धस्य भानं दर्शयत। सरसि प्रकारः शैवालम् इति प्रतीतो शैवालं विशेष्यं, तत्र प्रकारता विशेषणं। प्रकारतायां सरः विशेषणं। प्रकारतायां सरसः निरूपितत्वसम्बन्धः भासते। सरसि शैवालगतप्रकारतायाः निरूपकत्वसम्बन्धः लभ्यते। येन निरूप्यते स निरूपकः इति नियमः। शैवालगतप्रकारता सरसा निरूप्यते, अतः सरः शैवालनिष्ठप्रकारतायाः निरूपकं भवति। विशेषनिरूपिता प्रकारता, प्रकारता निरूपकः विशेष्यः इति यावत्। इत्थञ्च सरोनिष्ठविशेष्यता निरूपित शैवालनिष्ठप्रकारता, शैवालनिष्ठप्रकारता निरूपित सरोनिष्ठविशेष्यता इति निष्कर्षः। औन्नत्यस्य विशेष्यो गजः इति प्रतीतौ निरूप्यनिरूपकभावसम्बन्धस्य भानं दर्शयत। औन्नत्यस्य विशेष्यो गजः इति प्रतीतो गजः विशेष्यः, तत्र विशेष्यता विशेषणं। विशेष्यतायाम् औन्नत्यं विशेषणं। विशेष्यतायाम् औन्नत्यस्य निरूपितत्वसम्बन्धः भासते। औन्नत्ये विशेष्यतायाः निरूपकत्वसम्बन्धः लभ्यते। येन निरूप्यते स निरूपकः इति नियमः। गजगतविशेष्यता औन्नत्येन निरूप्यते, अतः औन्नत्यं गजनिष्ठविशेष्यतायाः निरूपकम्। प्रकारनिरूपिता विशेष्यता, विशेष्यता निरूपकः प्रकारः इति यावत्। अवच्छेद्य अवच्छेदकभावः कयोः भवति? साकांक्षस्य सामान्यधर्मस्य विशेषधर्मेण साकं विशेषसम्बन्धेन साकम् अवच्छेद्यावच्छेदकभावः भवति। कीदृशः धर्मः अवच्छेदकः भवति? अवच्छेद्यात् अन्यून अनतिरिक्तवृत्तिः धर्मः अवच्छेदको भवति। पटस्य कारणं तन्तवः इति प्रतीतो अवच्छेद्य अवच्छेदकभावसम्बन्धस्य भानं दर्शयत। पटस्य कारणं तन्तवः इति प्रतीतो तन्तवः विशेष्याः, तत्र कारणता विशेषणं प्रकारः। तन्तौ तन्तुत्वमपि विशेषणं विशेषतावच्छेदकम्। कारणता इति सामान्यधर्मः, तन्तुत्वम् इति विशेषधर्मः। तन्तुत्वे कारणतायाः अवच्छेदकत्वसम्बन्धः भासते। कारणतायां तन्तुत्वस्य अवच्छेद्यतासम्बन्धः लभ्यते। इत्थञ्च तयोः सामान्यधर्मविशेषधर्मयोः कारणता तन्तुत्वयोः प्रकारविशेषतावच्छेदकभाव आपन्नयोः अवच्छेद्य अवच्छेदकभावः लभ्यते। पटनिरूपितकारणतां तन्तुषु नियमयति तन्तुत्वमेव, न तद्व्यक्तित्वं। तन्तुनिष्ठकारणता अपेक्षया तद्व्यक्तित्वस्य न्यूनवृत्तित्वात्। नापि द्रव्यत्वं तन्तुनिष्ठकारणतापेक्षया द्रव्यत्वस्य अतिरिक्तवृत्तित्वात्। इत्थञ्च पटनिरूपिततन्तुनिष्ठकारणतायाः नियामकत्वात् तन्तुत्वम् अवच्छेदकम्। तन्नियम्यत्वेन कारणता अवच्छेद्या भवति। तन्तुत्वनिष्ठ अवच्छेदकता, तन्तुगतकारणतानिष्ठ अवच्छेद्यता। तन्तुत्वनिष्ठ अवच्छेदकता निरूपिता, तन्तुगतकारणतानिष्ठ अवच्छेद्यता। तन्तुगतकारणतानिष्ठ अवच्छेद्यता निरूपिता, तन्तुत्वनिष्ठ अवच्छेदकता इति निष्कर्षः। पटस्य कारणं तन्तवः इति प्रतीतौ पटकारणतयोः पटत्वकारणतयोश्च सम्बन्धभानं प्रदर्शयत। पटस्य कारणं तन्तवः इति प्रतीतौ कारणतायां पटः विशेषणं। पटस्य कारणतायां निरूपितत्वसम्बन्धः भासते। कारणतायाः पटे निरूपकत्वसम्बन्धः लभ्यते। पटे प्रतीयमानायाः तन्तुगतकारणतानिरूपकतायाः सामान्यधर्मस्य पटविशेषणीभूतेन पटत्वेन विशेषधर्मेण साकम् अवच्छेद्य अवच्छेदकभावः लभ्यते। तन्तुगतकारणतानिरूपकतां पटे नियमयति पटत्वमेव, न तु द्रव्यत्वं नापि तद्व्यक्तित्वम्।
अतः पटत्वम् अवच्छेदकम्। तेन नियम्यत्वात् निरूपकता अवच्छेद्या। कार्यतावच्छेदकधर्मः कारणतानिरूपकतावच्छेदको भवति इति फलितं। यथा पटत्वं तन्तुनिष्ठकारणतानिरूपकतावच्छेदकधर्मः इति। चलनस्य कार्यं विभागः इति प्रतीतौ अवच्छेद्य अवच्छेदकभावसम्बन्धभानं दर्शयत। चलनस्य कार्यं विभागः इति प्रतीतौ विभागः विशेष्यः, तत्र कार्यता विशेषणं प्रकारः, विभागत्वमपि विशेषणं विशेषतावच्छेदकम्। कार्यता इति सामान्यधर्मः, विभागत्वम् इति विशेषधर्मः। विभागत्वे कार्यतायाः अवच्छेदकत्वसम्बन्धः भासते, कार्यतायां विभागत्वस्य अवच्छेद्यतासम्बन्धः लभ्यते। इत्थञ्च तयोः सामान्यधर्मविशेषधर्मयोः कार्यता विभागत्वयोः प्रकारविशेषतावच्छेदकभाव आपन्नयोः अवच्छेद्य अवच्छेदकभावः लभ्यते। चलननिरूपितकार्यतां विभागे नियमयति विभागत्वमेव न तद्व्यक्तित्वम्। विभागनिष्ठकार्यतापेक्षया तद्व्यक्तित्वस्य न्यूनवृत्तित्वात्। नापि गुणत्वं विभागनिष्ठकार्यतापेक्षया गुणत्वस्य अतिरिक्तवृत्तित्वात्। इत्थञ्च चलननिरूपितविभागनिष्ठकार्यतायाः नियामकत्वात् विभागत्वम् अवच्छेदकम्। तन्नियम्यत्वेन कार्यता अवच्छेद्या भवति। विभागत्वनिष्ठ अवच्छेदकता विभागगतकार्यतानिष्ठ अवच्छेद्यता। विभागत्वनिष्ठ अवच्छेदकता निरूपिता विभागगतकार्यतानिष्ठ अवच्छेद्यता। विभागगतकार्यतानिष्ठ अवच्छेद्यता निरूपिता विभागत्वनिष्ठ अवच्छेदकता इति निष्कर्षः। चलनस्य कार्यं विभागः इति प्रतीतौ चलनकार्यतयोः चलनत्वकार्यतयोश्च सम्बन्धभानं प्रदर्शयत। चलनस्य कार्यं विभागः इति प्रतीतौ कार्यतायां चलनं विशेषणं। चलनस्य कार्यतायां निरूपितत्वसम्बन्धः भासते, कार्यतायाः चलने निरूपकत्वसम्बन्धः लभ्यते। चलने प्रतीयमानायाः विभागगतकार्यतानिरूपकतायाः सामान्यधर्मस्य चलनविशेषणीभूतेन चलनत्वेन विशेषधर्मेण साकम् अवच्छेद्य अवच्छेदकभावः लभ्यते। विभागगतकार्यतानिरूपकतां चलने नियमयति चलनत्वमेव, न तु सत्ता नापि तद्व्यक्तित्वम्। अतः चलनत्वम् अवच्छेदकम्। तेन नियम्यत्वात् निरूपकता अवच्छेद्या। कारणतावच्छेदकधर्मः कार्यतानिरूपकतावच्छेदको भवति इति फलितं। यथा चलनत्वं विभागनिष्ठकार्यतानिरूपकतावच्छेदकधर्मः इति। पतनव्यापकं गुरुत्वम् इति प्रतीतौ अवच्छेद्य अवच्छेदकभावसम्बन्धस्य भानं दर्शयत। पतनव्यापकं गुरुत्वम् इति प्रतीतौ गुरुत्वं विशेष्यं, तत्र व्यापकता विशेषणं प्रकारः। गुरुत्वे गुरुत्वत्वमपि विशेषणं विशेषतावच्छेदकम्। व्यापकता इति सामान्यधर्मः, गुरुत्वत्वम् इति विशेषधर्मः। गुरुत्वत्वे व्यापकतायाः अवच्छेदकत्वसम्बन्धः भासते, व्यापकतायां गुरुत्वस्य अवच्छेद्यतासम्बन्धः लभ्यते। इत्थञ्च तयोः सामान्यधर्मविशेषधर्मयोः व्यापकता गुरुत्वत्वयोः प्रकारविशेषतावच्छेदकभाव आपन्नयोः अवच्छेद्य अवच्छेदकभावः लभ्यते। पतननिरूपितव्यापकतां गुरुत्वे नियमयति गुरुत्वत्वमेव, न तद्व्यक्तित्वम्। गुरुत्वनिष्ठव्यापकतापेक्षया न्यूनवृत्तित्वात्। नापि गुणत्वं गुरुत्वनिष्ठकारणतापेक्षया गुणत्वस्य अतिरिक्तवृत्तित्वात्। इत्थञ्च पतननिरूपितगुरुत्वनिष्ठव्यापकतायाः नियामकत्वात् गुरुत्वत्वम् अवच्छेदकम्। तन्नियम्यत्वेन व्यापकता अवच्छेद्या भवति। गुरुत्वत्वनिष्ठ अवच्छेदकता गुरुत्वगतव्यापकतानिष्ठ अवच्छेद्यता। गुरुत्वत्वनिष्ठ अवच्छेदकता निरूपिता गुरुत्वगतव्यापकतानिष्ठ अवच्छेद्यता। गुरुत्वगतव्यापकतानिष्ठ अवच्छेद्यता निरूपित गुरुत्वत्वनिष्ठ अवच्छेदकता इति निष्कर्षः। पतनव्यापकं गुरुत्वम् इति प्रतीतौ पतनव्यापकतयोः पतनत्वव्यापकतयोश्च सम्बन्धभानं प्रदर्शयत। पतनव्यापकं गुरुत्वम् इति प्रतीतौ व्यापकतायां पतनं विशेषणं। पतनस्य व्यापकतायां निरूपितत्वसम्बन्धः भासते, व्यापकतायाः पतने निरूपकत्वसम्बन्धः लभ्यते। पतने प्रतीयमानायाः गुरुत्वगतव्यापकतानिरूपकतायाः
सामान्यधर्मस्य पतनविशेषणीभूतेन पतनत्वेन विशेषधर्मेण साकम् अवच्छेद्य अवच्छेदकभावः लभ्यते। गुरुत्वगतव्यापकतानिरूपकतां पतने नियमयति पतनत्वमेव, न तु क्रियात्वं नापि तद्व्यक्तित्वम्। अतः पतनत्वम् अवच्छेदकम्। तेन नियम्यत्वात् निरूपकता अवच्छेद्या। व्याप्यतावच्छेदकधर्मः व्यापकतानिरूपकतावच्छेदको भवति इति फलितम्। यथा पतनत्वं गुरुत्वनिष्ठव्यापकतानिरूपकतावच्छेदकधर्मः इति। प्राणसंयोगस्य व्याप्या चेष्टा इति प्रतीतौ अवच्छेद्य अवच्छेदकभावसम्बन्धभानं दर्शयत। प्राणसंयोगस्य व्याप्या चेष्टा इति प्रतीतौ चेष्टा विशेष्या। तत्र व्याप्यता विशेषणं प्रकारः। चेष्टायां चेष्टात्वमपि विशेषणं विशेषतावच्छेदकम्। व्याप्यता इति सामान्यधर्मः, चेष्टात्वम् इति विशेषधर्मः। चेष्टात्वे व्याप्यतायाः अवच्छेदकत्वसम्बन्धः भासते। व्याप्यतायां चेष्टात्वस्य अवच्छेद्यतासम्बन्धः लभ्यते। इत्थञ्च तयोः सामान्यधर्मविशेषधर्मयोः व्याप्यता चेष्टात्वयोः प्रकारविशेषतावच्छेदकभाव आपन्नयोः अवच्छेद्य अवच्छेदकभावः लभ्यते। प्राणसंयोगनिरूपितव्याप्यतां चेष्टायां नियमयति चेष्टात्वं, न तद्व्यक्तित्वम्। चेष्टानिष्ठव्याप्यतापेक्षया तद्व्यक्तित्वस्य न्यूनवृत्तित्वात्। नापि कर्मत्वं चेष्टानिष्ठव्याप्यतापेक्षया कर्मत्वस्य अतिरिक्तवृत्तित्वात्। इत्थञ्च प्राणसंयोगनिरूपितचेष्टानिष्ठव्याप्यतायाः नियामकत्वात् चेष्टात्वम् अवच्छेदकं। तन्नियम्यत्वेन व्याप्यता अवच्छेद्या भवति। चेष्टात्वनिष्ठ अवच्छेदकता चेष्टागतव्याप्यतानिष्ठ अवच्छेद्यता। चेष्टात्वनिष्ठ अवच्छेदकता निरूपिता चेष्टागतव्याप्यतानिष्ठ अवच्छेद्यता। चेष्टागतव्याप्यतानिष्ठ अवच्छेद्यता निरूपिता चेष्टात्वनिष्ठ अवच्छेदकता इति निष्कर्षः। प्राणसंयोगस्य व्याप्या चेष्टा इति प्रतीतौ प्राणसंयोगव्याप्यतयोः प्राणसंयोगत्वव्याप्यतयोश्च सम्बन्धभानं प्रदर्शयत। प्राणसंयोगस्य व्याप्या चेष्टा इति प्रतीतौ व्याप्यतायां प्राणसंयोगः विशेषणं। प्राणसंयोगस्य व्याप्यतायां निरूपितत्वसम्बन्धः भासते। व्याप्यतायाः प्राणसंयोगे निरूपकत्वसम्बन्धः लभ्यते। प्राणसंयोगे प्रतीयमानायाः चेष्टागतव्याप्यतानिरूपकतायाः सामान्यधर्मस्य प्राणसंयोगविशेषणीभूतेन प्राणसंयोगत्वेन विशेषधर्मेण साकम् अवच्छेद्य अवच्छेदकभावः लभ्यते। चेष्टागतव्याप्यतानिरूपकतां प्राणसंयोगे नियमयति प्राणसंयोगत्वमेव, न तु गुणत्वं नापि तद्व्यक्तित्वम्। अतः प्राणसंयोगत्वम् अवच्छेदकम्। तेन नियम्यत्वात् निरूपकता अवच्छेद्या। व्यापकतावच्छेदकधर्मः व्याप्यतानिरूपकतावच्छेदको भवति इति फलितम्। यथा प्राणसंयोगत्वं चेष्टानिष्ठव्याप्यतानिरूपकतावच्छेदकधर्मः इति।